श्रीमद् वाल्मीकिरामायणं बालकाण्डं पञ्चसप्ततितमः सर्गः। प्रार्थयमानं दशरथम् अनाधृत्यैव भार्गवः शैववैष्णवधनुषोः पुरावृत्तं निवेद्य वीर्यपरीक्षणाय रामं वैष्णवधनुरारोपणे अचोदयत्। रामदाशरथे वीर वीर्यं ते श्रूयतेऽद्भुतं धनुषो भेदनं चैव निखिलेन मया श्रुतं तदद्भुतमचिन्त्यं च भेदनं धनुषस्तथा तच्छ्रुत्वाहमनुप्राप्तो धनुगृह्यापरं शुभम्। तदितं घोरसङ्काशं झामदग्न्यं महद्धनुः पूरय शरेणैव स्वबलं दर्शयस्व च तदहं ते बलं दृष्ट्वा धनुषोऽप्यस्य पूरणे द्वन्द्वयुद्धं प्रदास्यामि वीर्यश्लाघ्यमहं तव। तस्य तद्वचनं श्रुत्वा राजा दशरथस्तदा विषण्णवदनो दीनः प्राञ्जलिर्वाक्यमब्रवीत्। क्षत्ररोषात् प्रशान्तस्त्वं ब्राह्मणश्च महातपाः बालानां मम पुत्राणाम् अभयं दातुमर्हसि। भार्गवानां कुले जातस्वाध्यायव्रतशालिनां सहस्राक्षे प्रतिज्ञाय शस्त्रं प्रक्षिप्तवानसि। सत्त्वं धर्मपरो भूत्वा कश्यपाय वसुन्धरां धत्वा वनमुपागम्य महेन्द्रकृतकेतनः मम सर्वविनाशाय सम्प्राप्तस्त्वं महामुने। न चैकास्मिन्हते रामे सर्वे जीवामहे वयं। ब्रुवत्येवं दशरथे जामदग्न्यः प्रतापवान् अनाधृत्य तु तद्वाक्यं राममेवाभ्यभाषत। इमे द्वे धनुषि श्रेष्ठे दिव्ये लोकापि पूजिते दृढे बलवती मुक्के सुकृते विश्वकर्मणा अनुसृष्टं सुरैरेकं त्रयम्बकाय युयुत्सवे त्रिपुरघ्नं नरश्रेष्ठ भग्नं काकुत्स्थयत्वया। इदं द्वितीयं दुर्धर्षं विष्णोर्धत्तं सुरोत्तमैः। तदितं वैष्णवं राम धनुः परपुरञ्जयम् समानसारं काकुत्स्थ रौद्रेण धनुषा द्विधं। तदा तु देवता सर्वा पृच्छन्ति स्म पितामहं क्षितिकण्ठस्य विष्णोश्च बलाबलनिरीक्षया अभिप्रायन्तु विज्ञाय देवतानां पितामहः। विरोधं जनयामास तयो सत्यवतां वरः विरोधे तु महद्युद्धम् अभवद्रो महर्षणं। क्षितिकण्ठस्य विष्णोश्च परस्परजयैषिणोः तदा तु जृम्बितं शैवं धनुर्भीमपराक्रमम्। हुङ्कारेण महादेवस्तम्भितोऽथ त्रिलोचनः देवैस्तदा समागप्य सर्षिसङ्घैः सचारणैः याचितौ प्रशमं तत्र जग्मतुस्तौ सुरोत्तमौ। जृम्बितं तद्धनु दृष्ट्वा शैवं विष्णुपराक्रमैः अधिकं मेनिरे विष्णुं देवा सर्षिगणास्तथा। धनुरुद्रस्तु संक्रुद्धो विदेहेषु महायशाः देवरातस्य राजर्षे ददौ हस्ते ससायकम्। इदं च वैष्णवं राम धनुः परपुरञ्जयम्। ऋचीके भार्गवे प्रादाद्विष्णुः स व्यासमुत्तमम् ऋचीकस्तु महातेजा पुत्रस्ताप्रतिकर्मणः। पितुर्मम ददौ दिव्यं जमदग्नेर्महात्मनः। न्यस्त्यशास्त्रे पितरिमे तपोबलसमन्विते अर्जुनो
विदते मृत्युं प्राकृतं प्राकृतां बुद्धिमास्थितः वदम प्रतिरूपन्तु पितुः श्रुत्वा सुदारुणं क्षत्रसुत्सादयं रोषाज्जातं जातमनेकशः पृथिवीं चाकिलां प्राप्य कश्यपाय महात्मने यज्ञस्यान्ते ददं राम दक्षिणां पुण्यकर्मणे दत्त्वा महेन्द्रनिलयस्तपो बलसमन्वितः श्रुत्वा तु धनुषो भेदं ततोऽहं धृतभागतः तदेवं वैष्णवं राम पितृपैतामहं महत् क्षत्रधर्मं पुरस्कृत्य गृह्णीष्व धनुरुत्तमं योजयस्व धनुश्रेष्ठे शरं परपुरञ्जयं यदि शक्तोऽसि काकुत्स्थ द्वन्द्वं दास्यामि मे ततः दास्यामि ते ततः यदि शक्तोऽसि काकुत्स्थ द्वन्द्वं दास्यामि ते ततः इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे पञ्चसप्ततितमः सर्गः।